हविः प्रजननं मे अस्तु दशवीरग्ं सर्वगणग्गो स्वस्ताये आत्मसनि प्रजासनि पशुसनि लोकसन्न्यभयसनि अग्निः प्रजां बहुलं मे करोत्वन्नं पयोरेतो अस्मासु धत्ता कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि कदलीगर्भसम्भूतं कर्पूरं सुप्रदीपिकाम् आरारदिग्यमहं गुरु मे वस्य मे वरदा भव कर्पूरनिराञ्जनं समर्पयामि जलेन शीतलीकरणं पुष्पैर्देवताभिवन्दनम् आरोग्यार्थे आत्माभिवन्दनं परमात्माभिवन्दनम् आरारदिग्रहणं हस्तौ प्रक्षालनम् मन्त्रपुष्पाञ्जलिः ॐ यज्ञेन यज्ञमयं दधे हवि